या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमां आद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। गुरुभ्यो नमः। सर्वेषाम् आगतानां स्वागतम्। सम्प्रति तद्धितानाम् अध्ययनम् अस्माभिः क्रियमाणम् अस्ति। एकनिमिषं शेर् करोमि। द्रष्टुं शक्नुवन्ति वा सर्वे? आं महोदय। आं दृश्यते दृश्यते महोदय। सप्तषु अर्थेषु तद्धितानाम् अध्ययनं कोविदस्तरे अस्माभिः क्रियमाणम् अस्ति। तेषु अपत्यार्थकाः तद्धिताः, भावार्थकाः तद्धिताः, तस्य इदं, मत्वर्थीयाः, तरप्तमपौ, अव्ययानि तथा विशेषार्थः इति। एतावत्पर्यन्तं पञ्चषु अर्थेषु येषाम् अध्ययनम् अस्माभिः समाप्तं। पुनरावलोकनं कृत्वा अद्यतनविषयं प्रति गच्छामः। अपत्यार्थकतद्धिताः। अप्रत्यय, अणप्रत्यय, अञप्रत्यय वा। रघोः अपत्यं पुमान् राघवः, वसुदेवस्य अपत्यं पुमान् वासुदेवः। ईय अथवा ई प्रत्ययः। दशरथस्य अपत्यं पुमान् दाशरथिः, शूरस्य अपत्यं पुमान् शौरिः। एय अथवा ढक् प्रत्ययः। आञ्जनेयः, अञ्जनायः अपत्यं पुमान् आञ्जनेयः। विनतायः अपत्यं पुमान् वैनतेयः। स्त्री अपत्यानि अपि भवति। जनकस्य अपत्यं स्त्री जानकी, द्रुपदस्य अपत्यं स्त्री द्रौपदी। पुनः विशिष्टा शब्दाः अपि अस्माभिः अधीताः। पुत्रस्य अपत्यं पुमान् पौत्रः, मातुलस्य अपत्यं पुमान् मातुलेयः। तद्धितेषु यदा यत् कित् अणित् प्रत्ययाः भवन्ति चेत् आदिवृद्धिः भवति। यथा शै ईय प्रत्यय भवति, अण प्रत्यय भवति, एतेषु आदिवृद्धिः भवति। प्रथमस्य स्वरस्य वृद्धि आदेशः। यदा आकार अस्ति चेत् आकार भवति। ईकार ईकार एकार ऐकार अस्ति चेत् ऐकार आदेशः भवति। ऊकार ऊकार ओकार औकार अस्ति चेत् औकार आदेशः भवति। पुनः भावार्थकाः तद्धिताः। कश्चित् गुणः प्रदर्शयति। शै प्रत्ययः अथवा य प्रत्ययः नपुंसकलिङ्गे भवति शब्दाः। शूरस्य भावः शौर्यं, मधुरस्य भावः माधुर्यं, सरलस्य भावः सारल्यम्। अत्र सर्वेषु आदिवृद्धिः भवति, यतोहि ञ इत् प्रत्ययः भवति। पुनः त्व प्रत्ययः अपि अस्माभिः दृष्टः। नपुंसकलिङ्गे एव शब्दाः भवन्ति। शूरत्वं, मधुरत्वं, सरलत्वं। समान अर्थ समानः भवति शूरस्य भावः। पुनः तल प्रत्ययः अपि भवति। ता इति अन्ते श्रूयते। मधुरता, शूरता, सरलता एते शब्दाः स्त्रीलिङ्ग शब्दाः सन्ति। अत्र द्रष्टव्यं यत् त्व प्रत्यान्त शब्दाः तथा तल प्रत्यान्त शब्दाः एतेषु आदिवृद्धिः न भवति। अत्र शौरत्वं नास्ति, शौरता इति अपि नास्ति, केवलं योजनं करणीयम्। पुनः सम्बन्धार्थकः तद्धितः। तस्य इदं,
लिंगत्रये अपि भवन्ति अप्रत्ययः अथवा अणप्रत्ययः शिवस्य अयं शैवः शिवस्य इयं शैवी शिवस्य इदं शैवम् य अथवा छ प्रत्ययः भारतीयः भारतस्य अयं भारतीयः भारतस्य इयं भारतीया भारतस्य इदं भारतीयम् मम इदं मदीयः मम इयं मदीया मम इदं मदीयम् तस्य इदं तदीयम् एतस्य इदं एतदीयम् यस्य इदं यदीयम्। पुनः मत्वर्थकाः तद्धिताः तद् अस्य अस्ति इत्यर्थे गुणः अस्य अस्ति धनम् अस्य अस्ति अकारान्त आकारान्त शब्देभ्यः वत् इति अन्तः श्रूयते अन्येषां मत् इति श्रूयते। धनम् अस्य अस्ति इति धनवत् इति प्रातिपदिकं भवति पुल्लिङ्गे धनवान् स्त्रीलिङ्गे धनवती नपुंसकलिङ्गे धनवत् इति भवति। समानरीत्या विद्या अस्य अस्ति विद्यावत् बुद्धिः अस्य अस्ति बुद्धिमत् पिता अस्य अस्ति पितृमत्। लिंगत्रये अपि भवति धनवान् धनवती धनवत् बुद्धिमान् बुद्धिमती बुद्धिमत्। अत्र द्रष्टव्यं ह्रस्व अकारान्तानां शब्द समानार्थे इनि प्रत्ययः अपि भवति केवलं ह्रस्व अकारान्तेभ्यः एव अयं प्रत्ययः युज्यते। धनम् अस्य अस्ति इति धनिन् इति प्रातिपदिकं भवति धनी धनिनी धनी इति। गुणिन् इति प्रातिपदिकं भवति गुणी गुणिनी गुणि पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे। अस्तु पुनः तरप् तमोप प्रत्ययः अस्माभिः अधीतौ द्वयोः तरप् कंपैरिजन बिटवीन टू आम्र नारंगयोः आम्रं मधुरतरम् मधुरतरः मधुरतरा मधुरतरम् त्रिषु लिङ्गेषु भवति। बहूनाम् अतिशये तमप् फलेषु आम्रं मधुरतमम् मधुरतमः मधुरतमा मधुरतमम्। एते बिन्दवः अस्माभिः एतावत् पर्यन्तम् अधीतम्। अधीतः। एतेषु कापि शङ्का अस्ति वा? न। यदा वीडियो उद्घाटयितुं शक्नुवन्ति चेत् सर्वे वीडियो उद्घाटयन्तु कृपया। एक लघु अभ्यासमाध्यमेन वयम् अस्य अद्यतनवर्गस्य प्रारम्भं कुर्मः। एकमेकं कृत्वा अहम् आह्वयामि, कृपया उत्तरं ददातु, भागं वहन्तु। पुत्राः अस्य सन्ति। भारती भगिनी आरम्भं करोतु। पुत्राः अस्य सन्ति, ध्यानेन पठन्तु, उत्तरं ददातु कृपया। पुत्राः अत्र केवलं मत्वर्थकः अस्ति, अतिशयार्थकः अस्ति मत्वर्थकाः तथा अतिशयार्थकः द्वयोः। हाँ पुत्रः मत्वर्थकाः पुत्रवान् पुत्रमती पुत्रमतम्। पुत्र शब्द अस्ति आम्। तर्हि किं भवति? अस्य सन्ति इति एव वक्तव्यं। त्रिषु लिङ्गेषु मया न उक्तम्। पुत्रस्य इदं पुत्रस्य अयं सम्बन्धार्थकः नास्ति अत्र। अत्र पश्यतु, मत्वर्थकः तथा अतिशयार्थकः एव। ध्वनि न श्रूयते भगिनी। क्षम्यतां महोदय, पुत्रः तु मातुः एव भवति, अतः पुत्रः अस्याः अस्ति। केन कारणेन पितुः न भवति वा? पितुः भवति किन्तु मातुः अपि भवति। किमर्थं मातुः अपि अनेन मया द्वयोः अस्य इति- वक्तुं शक्नुमः। न, अस्य इति लिखितमस्ति चेत् पुल्लिङ्गे एव वक्तव्यम्।
पुत्राः अस्याः- अस्य सन्ति पुत्रवान् पुत्रवती पुत्रवान् पुत्रवान् पुत्राः अथवा अस्य पुत्रवान् पुत्रवान् अथवा पुत्रवत् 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 अस्याः अस्ति चेत् पुत्रवती पुत्रवत्यो पुत्रवत्यः त्रिषु लिंगेषु त्रिषु वचनेषु आवश्यकं नास्ति अस्य अस्ति इति एकवचने एव so you have to first see what I have written, what I am asking, right? Asya means ekvachane eva, etayoho dvivachane, etesham bahuvachane. You have to answer accordingly. Okay, just don't jump on the conclusion that I have taught you only ekvachanam. So putraha asya santi, putravan अथवा पुत्रवत्. यदा इनि प्रत्यांत शब्द भवति चेत् किं रूपं भवति? सविता जी वक्तुं शक्नोति वा? पुत्रवान् पुत्रवती पुत्रवत् इनि प्रत्यांत शब्द पुत्र ओनली ना सर पुत्रवान् नहीं, वो तो वान जो है वो आपका मतु प्रत्यय हो गया। अच्छा जैसे मैंने गुणवान आपको बताया था, गुण हस्य अस्ति, गुणवान भी बताया था और एक और भी बताया था। so this will be पुत्रयः गुणी बताया था पुत्रया मैंने। इनी प्रत्यांत शब्द बताया था जो लास्ट में इन रहता है। हाँ तो गुणिन शब्द होगा। ओके तो इसमें क्या होगा? पुत्र अकारांत शब्द, ह्रस्व अकारांत शब्द। पुत्रिणः होगा महोदय। ना लगे से चाहिए तो पुत्रिणः अस्य सन्ति, अस्य अस्य सन्ति गुणी गुणी जैसा हाँ पुत्री पुत्रिणः केन कारणेन बहुवचने प्रयोगः? अस्य इस् ओन्ली वन् पुत्रिणः नास्ति पुत्रीन् गुणिन् पुत्री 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 गुणी केवलं पुत्री पुत्रीन् इति शब्द सम्यक् प्रातिपदिकं प्रथमा विभक्तौ पुल्लिंग शब्दे पुत्री एव भवति। पुत्री पुत्रिणौ पुत्रिणः। अवगम्यते वा? ह्रस्व अकारान्त शब्देभ्यः एव अयं प्रत्ययस्य प्रयोगः भवति। इन इति अन्ते श्रूयते पुत्रीन् गुणिन् इति धनिन् इति। इदानीं पतिः अस्याः अस्ति, पतिः अस्याः अस्ति। कुमाराज आईपैड सॉरी भवत्याः नाम विस्मृतवान्। कुमाराज आईपैड इति नाम्ना का अस्ति? अनम्यूट भवतु भगिनी। न श्रूयते इति भावयामि। पद्मावती भगिनी, भगिनी वदतु। पतिः अस्याः अस्ति। पतिः अस्याः अस्ति। पतिमती। उत्तमं, पतिमती। and इनि प्रत्ययेन इनि न भवति अत्र। अकारं नास्ति, अतः इनि अकारं नास्ति। पतिमती। सर्वे अवगन्तुं शक्नुवन्ति खलु? इदानीं मैथिली भगिनी, बन्धवः एतेषां सन्ति। बन्धवः एतेषां षष्ठी बहुवचनं बन्धवः। दिस् आल्सो शुड बी इन षष्ठी बहुवचनं महोदय। आम्। बन्धवः बन्धवन्तौ बन्धवः बान्धवेषु सप्तमी केन न कारणेन? सप्त ओ एतेषां बान्धवत्सु नो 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 सप्तमी विभक्ति केन कारणेन? प्रथमा विभक्तौ एव भवति खलु? ओ अस्तु
So bandhavan. No, एतेषां। bandhavan अपि न. ध्यानेन शृण्वन्तु, विस्मरन्तु पुनः मया किं पाठितम् आसीत्। उकारान्त शब्दः अस्ति, तर्हि किं भवति? उकारान्त शब्दः वृद्धि आदेशः भवति, औकारः अत्र आदेशः ह्रस्वकारः अस्ति। कथं भवति भगिनी? किं महोदय? अत्र तु वृद्धि आदेशः नास्ति खलु? आम् आम्। इयत् प्रत्ययः नास्ति अत्र। अण् प्रत्ययः अस्ति तत्र। बन्धवः एतेषां सन्ति। बन्धवः कस्य रूपम् अस्ति अत्र? कस्य शब्दस्य? बन्धु प्रातिपदिकं किम्? बन्धु बन्धु। उकारः। इदानीम् एतस्मिन् मतु प्रत्यययोजनं करोतु। गुरु गुरवः। हाँ, तत्तु अवगतं, परन्तु प्रातिपदिकं गुरु एव भवति खलु? अनेन सह मतु प्रत्ययस्य योजनं करोतु। किं भवति? मतु प्रत्यय प्रथमा विभक्तौ वकारः व अधिकम् आय अस्ति। तदपि ह्रस्वकारः, प्रातिपदिकम् अत्र बन्धुमान्। बन्धु उकारः अस्ति। यदा अस्माभिः किम् अधीतम् एतावत् पर्यन्तं? Just remember what we have studied till now, last 2 classes. अकारान्त आकारान्त अस्ति चेत् किं रूपं भवति? वान्वति। अत्र एते अकार आकारान्त विहाय शब्दाः सन्ति, तेषु किं भवति? मान्मति। अत्र एतेषाम् इति पुल्लिङ्ग अथवा नपुंसकलिङ्गे भवति खलु? एतासां यदा मया लिखितम् आसीत् तत्र मति इति भवेत्, स्त्रीलिङ्गे भवेत्, परन्तु अत्र किम् अस्ति? एतेषां किं स्यात् अत्र? बन्धुमत् इति प्रातिपदिकं भवती प्राप्तवती। बन्धुमत् इति प्रातिपदिकं। बन्धुमत्। आम्। तर्हि रूपं कथं भवति? बन्धुमतः। सा एव वदति। प्रथमा विभक्तौ किं रूपं भवति बहुवचने? बन्धुमत् इति शब्दं बन्धुमतः सर्वे अवगन्तुं शक्नुवन्ति वा? I have to tell this only in Prathama Bahuvachanam. Yes. Oh, because this is Bahuvachanam. We have to see this one. Asya is Prathama, etayoho is Dvivachanam, and this etesham is Bahuvachanam. So the number of person will change accordingly. Prathama vibhakti samanameva bhavati, parantu vachanam bhidyate. So I have to go to the Pratipadika Rupam of that and I have to derive from that. So we have to first read what is the Pratipadikam. Here Bandhavaha asti khalu. Tatra Bahuvachane asti. Bandhu iti Pratipadikam. Atra Ukaranta asti chet yada matu pratyasya yojanena bandhumat iti shabda bhavati. Bandhumat iti Pratipadikam. Yato etesham यथा अथवा नपुंसकलिंगे भवति अथवा पुल्लिंगे भवति, परंतु रूपाणि समानमेव भवन्ति खलु? अतः बन्धुमन्तः। धन्यवादः महोदय। महोदय, प्रथमा विभक्ति एकवचनम् अस्तु चेत् बन्धुमान् अथवा बन्धुमत् नपुंसकलिंगे बन्धुमत्। भवत्याः नाम परिवर्तनं करोतु कृपया। मम माता गृहे अस्ति। मम अग्रजः टाब् यूस् करोमि। अस्तु, अहं कुमारभगिनी एव वदामि खलु?
शंकर भ्राता वदतु कृपया। प्रज्ञा अस्य या। अस्ति। प्रज्ञावान, प्रज्ञा प्रज्ञावान, प्रज्ञावान अथवा नपुंसकलिंगे प्रज्ञावत। प्रज्ञावत्। उत्तमं, धन्यवादः। इदानीं सुन्दरेश महोदय, गुणः अस्याः गुणाः गुणवान अस्याः गुणी अस्याः गुणवती गुणवती गुणवत इनि प्रत्ययान्त शब्दः गुणवत गुणवती गुणवत्यौ अस्याः इस् एकवचनम् अस्तु। सो हम्म। गुणाः अस्याः सन्ति। एकस्मिन्नेव जने बहवः गुणाः स्युः, अतः गुणाः अस्याः सन्ति। अस्याः इति का लिङ्गं, किं लिङ्गं भवति? स्त्रीलिङ्गं स्त्रीलिङ्गे भवति। गुणाः अस्याः सन्ति किं भवति? अत्र मतुबन्तरूपं किं भवति? गुणवत् इति प्रातिपदिकं। गुणवती गुणवती गुणवत्यौ इदानीं गुणवती गुणवत्यः गुणवत्यः एकमेव प्रथम एकवचनमेव अस्ति खलु अत्र? अस्याः एकवचनं। महोदय, can you increase your mic's volume महोदय किञ्चित् उपरि? धन्यवादः। इदानीं श्रूयते? Maybe a little more higher is also better. Just let me. I have to change my microphone. Give me one time. ध्वनिः न्यूनः आगच्छति। आवश्यक। इदानीं श्रूयते? सम्यक् सम्यक् श्रूयते। श्रूयते। तर्हि प्रज्ञा अस्य अस्ति, प्रज्ञावान् इति भवान् उक्तवान्। गुणाः अस्याः सन्ति। गुणवती इति अस्माभिः प्राप्तम्। यदा इनि प्रत्ययान्त शब्दः भवति चेत् किं भवति? गुणिनी अकारान्त, ह्रस्व अकारान्त शब्दः। अनेन इनि प्रत्ययान्त शब्दः अपि भवितुम् अर्हति। गुणिनी गुणिन्यौ गुणिन्यः गुणिन्यः केन कारणेन बहुवचने भगिनी वदति? अस्याः सन्ति। अस्याः किं रूपम्? एकवचने एव खलु? अस्याः एकवचनमेव। मेषो च सन्ति है, अतः बहुवचन। लेकिन क्या सन्ति में है, किसका है? गुणाः सन्ति। मिस्टेक हो गुणाः गया। सन्ति। करेक्ट। अस्याः एकवचनमेव। स्त्रियाम् एक स्त्री अस्ति, गुणिनी एव। तस्यां बहवः गुणाः सन्ति। तर्हि इनि प्रत्ययान्त रूपं किं भवति? गुणी इति पुल्लिङ्गे शब्दः भवति। चलो इदानीं वदतु। गुणिनी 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 सर्वे विस्मृतवन्तः। एक सप्ताह जातः, सर्वे विस्मृतवन्तः। दीर्घ इकार नदी व चलिष्यति वा? महोदय, एवरेज इस् यदि 60 भवती प्लस महोदय। चालयितुम् इच्छति, यदा भवती चालयितुम् इच्छति तदा एव सा चलिष्यति, अन्यथा कथं चलति? गुणे गुणिनी गुणी। परन्तु अस्याः इति स्त्रीलिङ्गे अस्ति चेत् वयं गुणिनी एव स्वीकुर्मः। गुणवती अथवा गुणिनी। सर्वैः अवगम्यते वा? Like that we also have sannyasini. Sannyas. तो अकारान्त शब्द, ह्रस्व अकारान्त शब्देभ्यः इनि प्रत्यय योजनं भवति, अन्य कुत्रापि न भवति। त्रिशूलम् अस्य अस्ति। कार्तिकेय महोदय, भवान् भागं वोढुम् इच्छति वा? त्रिशूलम् अस्य अस्ति।
इनि प्रत्यय त्रिशूली त्रिशूली मतु प्रत्यांत त्रिशूली తర్వాత త్రిశూలవాన్ త్రిశూలిని త్రిశూలి త్రిశూలుని न त्रिशूलिनि मतु प्रत्यांत त्रिशूली इति तु अस्ति हाँ महोदय पुल्लिंगे शब्द त्रिशूली इति भवति हाँ महोदय नपुंसकलिंगे किं भवति नपुंसकलिंगे त्रिशूली इति भवति त्रिशूली इदानीं इनि प्रत्यांत शब्दः भवन् इदानीम् अलं समाप्तम् इदानीं मतु प्रत्यय शब्दः भवन् वदतु मतु प्रत्यय इति త్రిశూలవత్ त्रिशूलवत् अन्य कोऽपि मा वदतु त्रिशूलवत् त्रिशूलवान् त्रिशूलवती त्रिशूलवान् त्रिशूल त्रिशूलवती त्रिशूलवत् केन कारणेन वति अस्य अस्य इति लिखितमस्ति खलु हाँ महोदय इट विल बी ओनली पुल्लिंग और नपुंसकलिंग अस्य इट कैनॉट बी स्त्रीलिंग शब्द हाँ महोदय so what will be the rupam त्रिशूल this is matu pratyant शब्द त्रिशूल सविता जी मा वदतु कृपया त्रिशूलवान् त्रिशूलवत् त्रिशूलवान् त्रिशूलवत् उत्तमम् एक वीणा सन्देहः अस्ति त्रिशूलं how did it become त्रिशूली इनि प्रत्यांत शब्द त्रिशूल इति प्रातिपदिकं फल शब्दवत् यदा नपुंसकलिंग अस्ति चेत् अम् इति योजनं भवति तस्य परन्तु मूल शब्दः किं फल इति अत्र मूल शब्द त्रिशूल एव ह्रस्वकारान्त शब्द ह्रस्वकारान्त नपुंसकलिंग शब्द फल इति वयं वदामः खलु आम् अस्तु यहाँ वीणा त्रिशूलिनी होगा ना महोदय क्या चीज? अस्याः होगा तो इसमें त्रिशूलम अस्य अस्ति उसकी जगह त्रिशूलम अस्याः अस्ति तर्हि त्रिशूलिनी होगा ना त्रिशूलिनी और धन्यवाद। मतु वाला भी बोल दीजिए त्रिशूलमति क्यों मती ना मति मतुप नहीं होगा उसमें तो वत ही होगा तो क्या होगा बताइए त्रिशूलवान त्रिशूलवती त्रिशूलवती वत नहीं होगा आप देखिए मैंने क्या नपुंसकलिंग पूछा है होगा यहाँ पर तो आपने जो पूछा कि यदि स्त्रीलिंग में होगा अस्याः अस्याः तो फिर त्रिशूलवान क्यों आएगा त्रिशूलवती ही त्रिशूलवती। आएगा मैं तीनों बोल दिया अस्या अस्याः अस्या नहीं ये परीक्षा में आज वैसे नहीं लिख सकते परीक्षा में आपको देखना पड़ेगा पूछा क्या है आपने अपने नॉलेज के लिए बोल दिया ठीक है लेकिन अब एग्जाम में आप ऐसे नहीं लिख सकते आपका तीनों मार्क कटेगा सत्यम श्री ही एतासाम अस्ति वीणा out अस्य वीणाः you have left out one अच्छा वीणा वीणास्। अस्याः अस्ति सविता जी वदतु वीणा अस्याः अस्ति अस्या वीणावती वीणावती उत्तमं वीणावती एंड वीणिनी इन्हीं नहीं होगा क्यों होगा बताइए इन्हीं कब होता है जब इकावंत हो नहीं अकारांत अकारांत होगा तभी होगा इन्हीं प्रत्यय तो ये वीणा अकावंत नहीं है सर आकारांत है ना आकावंत है हाँ जी सर आकावंत है हाँ तो वीणावती वीणावती श्री ही एतासाम अस्ति श्री ही एतासाम अस्ति मैंने सर्वे केन कारणेन वीडियो वदतु कोऽपि चित्राजी महोदय चित्राजी स्वागतम चित्राजी श्री ही एतासाम अस्ति श्रीवती कृपया उच्चैः वदतु श्रीवती केन कारणेन श्रीवती एतासाम एतासाम्
षष्ठी षष्ठी षष्ठीवचनं षष्ठी बहुवचनम् अस्ति चेत् षष्ठी कथं भवति भवति? श्री श्रीः स्त्रीलिंग अस्ति। अहं वदामि। नहीं, आपको ये स्त्रीलिंग नहीं देखना है, आपको पहले ये देखना है। ये क्या है? एतासाम। हाँ, तो एतासाम से क्या आपको मन में आता है? व्हाट विल द रूप ऑफ पुल्लिंग, स्त्रीलिंग और नपुंसकलिंग? किं भवितुमर्हति? स्त्रीलिंग स्त्रीलिंग हाँ, स्त्रीलिंग। तर्हि यस्मिन् श्री अस्ति अथवा यस्य समीपे श्री अस्ति हाँ, सा स्त्री अस्ति। इदानीं वदतु। श्री श्री एतासाम् इति किं वचनं? श्रीवता श्रीवता हाँ, वचनं किं वचि? एक वचनं, बहुवचनं, द्विवचनं वा? बहुवचनं। हाँ, तर्हि बहवः स्त्रियः सन्ति। इदानीं वदतु। श्रीमत्याः। Approach the word gradually. पहले श्री मतु प्रत्यांत शब्द है किं भवति? श्रीवताः। Sorry, I don't know. I will tell sir. श्रीमत्याः। कुमारा श्रीमत्याः। भगिनी वदतु। कुमारा जाइपेड भगिनी वदतु। श्रीमत्यः सर। श्रीमत्यः, उत्तमं। श्रीमत्यः, श्रीमती, श्रीमत्यौ, श्रीमत्यः। श्रीमती इति नदी रूपं भवति खलु, दीर्घ इकारान्त शब्द। So name is kept as Srimati. श्रीमती इज प्रथमा विभक्तौ, परन्तु यदि बहवः प्रथमा विभक्तौ एक वचनं, अनन्तरं बहुवचने अस्ति, तत्र बहुवचने रूपं किं भवति? श्रीमत्यः। अस्तु। शर्मिला मशालकर महोदय, भगिनी भागं वहतु इच्छति वा? I will try. हाँ, ट्राई करोतु। मधु एतयोः अस्ति। आदौ पश्यतु, अस्मिन् एतयोः इति का विभक्ति, किं वचनम्? एतयोः द्विवचन, स्त्रीलिंग, षष्ठी विभक्ति। पुल्लिंगे अपि भवति, स्त्रीलिंगे अपि एतयोः भवति। षष्ठी विभक्ति, षष्ठी द्विवचने। द्विवचन। हाँ, इदानीं द्विवचनं वदतु। द्विवचने मधुः। सबसे पहले आपको उसमें प्रत्यय लगाना है, मत और वत। मधुवत। मधुवत नहीं होगा। वत किसमें होता है? अकारांत या आकारांत होगा उसमें। अकारांत या आकारांत होगा तो वत होगा, और अन्य कोई स्वर होगा तो मत होगा। आपको प्रातिपदिकम मिला? क्या मिला आपको प्रातिपदिकम? प्रातिपदिकम मधु होगा। मधु प्रातिपदिक मधु का नहीं, जिसके पास है वो मधु, जिसके पास है वो दोनों क्या बोलते हैं उसको? मधी क्या? नहीं, आप बताइए। अन्य नहीं पद्मावती, अन्य कोऽपि मा वदतु, सा जानाति, सा एव वदति। ददामि वा? नहीं, देखिए, सबसे पहले हम लोग क्या करेंगे? मधु शब्द लिया, उसके साथ में मतुप प्रत्यय जोड़ा। मतुप का मत खाली बाकी रहता है, ठीक है? मधु और क्या जुड़ेगा? मधु और मत। मधुमत ये प्रातिपदिकम, हाँ, जो रूट वर्ड हो गया। अब उसको आपको स्त्रीलिंग में चेंज करना है। मधुमती हो गया। अब उसको आपको द्विवचन में बताना है। नदी शब्द मधुमत्यौ, उत्तम। इसमें स्त्रीलिंग भी है और पुल्लिंग में भी है, तो आप मधुमंतौ भी हो सकता है, मधुमत्यौ भी हो सकता है। एतयोः शब्द है वो कॉमन है।
ठीक है, एतयोः स्त्रीलिंग में भी होगा और नपुंसकलिंग में पुल्लिंग में भी होगा। मधुमन्तौ भी होगा, मधुमत्यौ भी होगा। समझ में आ रहा है आपको? हाँ जी। सर ये षष्ठी में ही बताना है ना वापस? हाँ, ये षष्ठी ही है, षष्ठी में बताना नहीं है। मत्योः होगा ना सर? नहीं नहीं नहीं, मैं क्या पूछ रहा हूँ, ये जो है मैं वो आदमी या स्त्री को रेफर करता हूँ जिसके पास में मधु है, तो वो आदमी क्या हुआ, उसकी षष्ठी विभक्ति नहीं है। वो आदमी जब या औरत होगा वो उसको तो प्रथमा विभक्ति में आप बताएंगे। ओके, मत्यो। जब कोई भी संज्ञा करनी होती है हम लोग तो सिर्फ प्रथमा विभक्ति में ही बोली जाती है उसको। ओके, जैसे यही फल है, कंफ्यूजन है, ये फलम मुझे है, घट कंफ्यूजन है, था सर। हाँ, पत्रम है, उसको हम लोग षष्ठी में नहीं बोलते। ओके, हमेशा बोलते आंसर निर्देश प्रथमा में करते हो आना तो चाहिए। प्रथमा विभक्ति। We had the same doubt इति एतासाम् एतयोः इति षष्ठी विभक्ति अस्ति, परंतु परंतु ये किसके लिए है षष्ठी विभक्ति के, इसको मैं ग्रुप के हिसाब से मैं उसका गुण किसमें है या किसके पास है, वो अर्थ में ये एतस्य अथवा अस्य अस्ति, एतयोः अस्ति, एतेषाम अस्ति, इसी में बोल रहा हूँ कि ये चीज जो है वो किसके पास है, कस्य समीपे अस्ति। वही कंफ्यूजन था सर कि आंसर भी षष्ठी में देना है या हाँ, ऐसे ये षष्ठी में लेना नहीं है। जब हम लोग उसको जब वाक्य में प्रयोग करेंगे तब उसका षष्ठी में होगा। महोदय, अत्र नपुंसकलिङ्गे धनवती अपि नो मधुमती अपि वक्तुं शक्नोति वा? नपुंसकलिङ्गे मधुमत्यो भवति। मधुमन्तौ, मधुमत्यो, मधुवती, मधुमंती, धनवती, हाँ, यस यस यस, मधुमंती, मधुमंती, हाँ ठीक, जगत शब्दवत। सुखम अस्य अस्ति। युगल जी स्वागतम। सुखम अस्य अस्ति। हरि ओम महोदय, नमो नमः। हरि ओम, स्वागत। सुखम अस्य अस्ति, मत प्रत्यय सुखमत, एक निमिषम, सुखमत भवति प्रातिपदिकम अस्य ना सुखमत न भवति। हाँ, सुखमत नहीं होगा, सुखीमत। हाँ, मुझे मत पूछिए क्या होगा, आप बताइए। एक निमिष महोदय, सुखम, सुख जिसके पास है वो, हाँ, सुख और प्रातिपदिकम। आपने आगे वाला क्लास देखा है क्या? ना महोदय। तो फिर आप सुनिए अभी। और कौन बोलेगा? शर्मिला जी, आप फिर से प्रयत्न करिए। सुखम अस्य अस्ति। सुखवती, अस्य, सुखवती, अस्य कौन सा लिंग हुआ? सुखवान, सुखवान। सुखवान। और नपुंसक लिंग में क्या होगा? सुखवान, सुखवती, सुखवत, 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 सुखवान, सुखवती, सुखवत, सुखवान, सुखवान, सुखवत। हाँ, सुखवत और सुखवान, सुखवान। ठीक है। अब मैं इन्हीं प्रत्यंत शब्द में क्या होगा बताइए। राधे राधे जी, गुड मॉर्निंग सर। इन्हीं प्रत्यांत शब्द, हम लोग ह्रस्वकारांत शब्द में इन्हीं प्रत्यांत भी करते हैं, जैसे गुणा को गुणी किया हम लोग ने, तो सुख को क्या होगा? सुखी होगा। सुखी प्रत्यय वो पुल्लिंग में होगा, और नपुंसकलिंग में सुखी इक्वल है, समान है, खाली उसको ह्रस्व करना है। सुखी, वारी शब्दवत। सुखी, सुखवान, सुखी, सुखीनी, सुखीनी नहीं, सुखीनी स्त्रीलिंग में होगा। ये नपुंसकलिंग में सुखी शब्द है। वारी, वारिणो, वारिण, हाँ, सुखी सॉरी, वारी, वारिणी, वारिणी। सुखी होगा। सुखी आपको पुल्लिंग में होगा, और नपुंसकलिंग में सुखी, सुखी, ह्रस्व इकारांत। सुखी, हाँ,
सुखी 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 सुखिनी सुखीनि। सुखीनि हाँ। अहङ्कारः एतेषाम् अस्ति। पद्मावती भगिनी, अहङ्कारः एतेषाम् अस्ति। Ahankarah, akara ending, sir. So in Matu Pratyayam, Ahankaravat is the Pratipadik. And Etesam Strilinga, Etasam Strilinga Bahuvachana. So Akankara. एतेषाम् अस्ति। Etesam. Okay, Etesam means it could be either Pullingam or Napumsakalingam. Yes. So Ahankaravat, so Akankaravan, Van, Vantau, Vantah, Ahankaravantah, Pullingam. And Ahankaravat, Jahat, Ahankaravat, Jahat, Jahati, Jahanti, Ahankaravanti. अहङ्कारवन्ति। उत्तमम्। Anti. वन्ति सम्यक् वा वति सम्यक् वा? देयर आर सम अहङ्कारः अकारान्त शब्द अकारान्त आकार अस्ति चेत् वत् इति भवति। बहुवचनं अहङ्कारवन्तः जगति जगन्ति यदा इनि प्रत्यांत भवन्ति चरि अहङ्कारी। सर अहङ्कारवत् इति like declined like भवत् शब्द भवान् भवन्तौ अहङ्कार वन्तः अहङ्कारवन् अहङ्कार अहङ्कारवन्तः वन्तौ वन्तः अहङ्कारवान् अहङ्कारवन्तौ अहङ्कारवन्तः। आम्। एंड इनि प्रत्यांत भवति चेत् अहङ्कारी। अहङ्कार्यौ अहङ्कार्यः अहङ्कारी अहङ्कारी नौ अहङ्कारिणः। नकार अस्ति अहङ्कारिन् इति प्रातिपदिकम् अस्ति। we forget about the प्रातिपदिकम्। स्त्रीलिंगे अहङ्कारिणी इति। हाँ, अहङ्कारिणी इति स्त्रीलिंगे भवति। अहङ्कारी शब्द नपुंसकलिंगे भवति। परन्तु नकारान्तः महोदय नकारांत शब्द, इनंत शब्द, टू बी प्रिसाइज इट इज इनंत शब्द। सो बट नकारांत भवत् शब्दवत् अथवा अत्र वारि शब्दवत् अवगन्तुं शक्नुवन्ति वा सर्वे? आम्। या शङ्का अस्ति चेत् पृच्छन्तु। खलु वारी वारिणी वारी वारिणी वारीनि वर्णी यस्। अहङ्कारस्य कृते नपुंसकलिङ्गे किं भवितुं शक्नोति? अहङ्कार जगति जगन्ति प्रमाणेन चलिष्यति वा? एतेषां बहुवचने एव। बहुवचने तो अहङ्कारवन्तः अहङ्कारवन्तः इति पुल्लिङ्गे भवति। अहङ्कारवान् वन्तः। हाँ महोदय, अहङ्कार पुल्लिंगे भवति या नपुंसकलिंगे भवति कथं जानामि? अहङ्कारः तु मया लिखितम् अस्ति खलु पुल्लिङ्गे। अत्र एतेषाम् इति अस्माभिः द्रष्टव्यम्। नपुंसकलिङ्गे अपि भवति, पुल्लिङ्गे अपि भवितुम् अर्हति। अहङ्कारम् इत्युक्ते नपुंसकलिङ्गं मध्ये भवति महोदय। अहङ्कारं अहङ्कारः पुल्लिङ्ग शब्दः अस्ति। अस्तु अस्तु। एतेषां पश्यतु। एतेषां पश्यतु। यदा एतासां स्यात् चेत् स्त्रीलिङ्गे। पुल्लिङ्ग नपुंसकलिङ्गे तृतीया आरभ्य सप्तमी पर्यन्तं समानावेव रूपाणि भवन्ति। नपुंसकलिङ्गे अहङ्कारः तस्य किं भविष्यति? भवती एव वदतु। अहङ्कारवत् इति प्रातिपदिकं भवति खलु। वत् नपुंसकलिङ्गे। जगत् शब्दस्य जगन्ति अहङ्कारवन्ति रस्ववन्ति अहङ्कारवन्ति अस्ति। अहङ्कारवन्ति। धृतिः एतस्याः अस्ति। धृतिः एतस्याः अस्ति। शंकर महोदय। धृतिमतिः धृतिमत्यौ धृतिमत्यः। पुनः एकवारं।
नहीं एकवचन है। धृतिमत्या एकवचनमेव। धृतिमत् धृतिमति धृति धृतिमति एव। एतस्याः धृतिमति एतस्याः एकवचनमेव। ओके ओके धृतिमति। तत्र उत्तराणि लिखितानि सन्ति। तत्र पश्यतु, पुत्रवान् अथवा पुत्री इति प्रत्यान्त, पतिमती, बन्धुमन्तः, प्रज्ञावान्, गुणवती, गुणिनी, त्रिशूलवान् अथवा त्रिशूली, वीणावती, श्रीमत्यः, मधुमन्तौ मधुमत्यौ, सुखवान् अथवा सुखी, अहंकारवन्तः, अहंकारिणः, द्युतिमती। सर्वे ही अवगम्यते वा? हाँ समझ रहे हैं सब? फिर लास्ट में फिर नेक्स्ट क्लास में भूल नहीं तो जाएंगे आप? हो सकता है। हो सकता है। कितना कॉन्फिडेंस से ये बोल दिया कि हो सकता है, भूल जाएंगे हम लोग। नहीं सर, पढ़ के आएंगे हम। एवमेव। अस्तु। हास्यकणिका। हाँ, हास्यकणिका। इदानीं कुचितेन तरपतमपेन रिक्तस्थानं पूरयत। तरप तमप का हम लोग ने अभ्यास लास्ट में हम लोग ने किया था, लास्ट क्लास में। तो एक एक करके आप आरंभ, चलिए भारती जी आप आरंभ करिए। नारीषु शकुन्तला शकुन्तला सुंदरतमा। सुन्दरतमा, उत्तम। शोभना भगिनी, भगिनी वदतु। Mahodaya, regarding this, I have a doubt. I'll ask after. हाँ, this once is this is over. finished. हाँ, पतिव्रतासु अरुन्धति श्रेष्ठतमा। श्रेष्ठतमा, उत्तम। युगल जी एक मिनट इसको खत्म कर लेने दीजिए, मैं बाद में बोल देता हूँ। तृतीया है मैथिली जी। गंगा यमुनयोः गंगा दीर्घतमा। नहीं। अन्य कोऽपि मा वदतु। That's what I was telling. I have a doubt about Taraga. The Tara is a comparison. comparison between two, and Tama is comparison among many. So, he, Dirgha Taraha. Taraha or Taraha I should use, Mahodaya. Dirgha Ganga Tara. is Dirgha Ganga Tara. is strilinga shabda, so Dirgha Tara. Dirgha Tara. Shankar Mahoday, Chaturtham. Yes. Shushma योः सुषमा कुशातरा। पुनः एकवारं। कुशातरा। केन कारणे कृशा? 1 minute. कृशतरा। कृशतरा, कृशतरा। कृशतरा इत्युक्ते? Thinner. Thinner. Oh, Hrisha. Okay. Hrisha. सविता जी पंचमम। पांडवेषु युधिष्ठिरः गुणवत् तमः गुणवत्तमः, उत्तमम्। पांडवेषु युधिष्ठिरः गुणवत्तमः। इदानीं अहम् आह्वयामि। कुमुद्जी भगिनी वदतु। कुमुद् महोदय कुत्र गतवती? भुवनेश्वरी जी भगिनी वदति वा? आं महोदय। हाँ, कृपया षष्ठः वाक्यम्। काकमयूरयोः काकस्य स्वरः कर्कशतरः। उत्तमं, कर्कशतरः। धन्यवादः भगिनी। धन्यवादः। वसुप्रभा भगिनी सप्तमम्। क्षम्यतां महोदय, इदानीं शृङ्गेरीतः आगतवन्तः। परन्तु एतत् तु अस्माभिः पूर्वस्यां कक्षायाम् एव कृतम्। आं महोदय। तत् केवलं रिपीटेशन् भवति। आं महोदय। मीनाशा माते कृपया वक्तुं शक्नोति वा? वदामि। કેટલામો નંબર છે વાક્યનો? 7મો. 7. સર સપ્તમો.
गृहेषु बुधः सूर्यस्य समीपः। गृहेषु बुधः सूर्यस्य समीपतमः। तमः समीपतमः तमः हाँ। तमः उत्तमं। शान्तला भगिनी अष्टमम्। पर्वतेषु हिमालयः उन्नततमः। उन्नततमः उत्तमम्। मीता बी पटेल महोदय नवमं वाक्यम्। महोदय भाषः कालिदासयोः भाषः पूर्वोत्तरः। पूर्वतरः उत्तमं धन्यवादः। धन्यवादः। दीप गोविंद महोदय महोदया वा तूल दशमं वाक्यं कृपया वदति वा? कुमुद महोदय सुनीति भगाली अहं वक्तुं वदामि शक्नोति? महोदय। हाँ, ये जनाः एतावत्पर्यन्तं न उक्तं तैः तान् अहम् आह्वयामि। अनन्तरं मां वदतु। कथमं वाक्यं मया वक्तव्यं? न न दशमं वाक्यम्। आमां वदामि। तूल अश्मनोः तूलः लघुतरः। लघुतरः उत्तमम्। महोदय तूल इत्युक्ते किम्? अश्मनः कॉटन कार्पासः कॉटन। अश्मन अश्मा इत्युक्ते स्टोन। अश्मन् इति प्रातिपदिकम्। अश्मा प्रथमा विभक्तौ अश्मा। प्रातिपदिकम् अश्मन्। अश्मन् प्रातिपदिकम्। तूल इत्युक्ते किं महोदय? कार्पासः कॉटन। बॉटल वाटर बॉटल। सूतर। रुई इसको हिंदी में बोलते हैं। ओके ओके क्वार्टर कॉटन कॉटन। अस्तु अस्तु कॉटन। इदानीं कुमारास् आईपैड महोदय एकादशतम। भाषासु संस्कृतभाषा मधुरतमा। मधुरतमा उत्तमम्। इदानीं अहम् आह्वयामि वी उमा भगिनी। Namaste, sir. This is my नमस्ते first स्वागत। class. I will try to answer. प्लीज। Which one? 12th one. चीना अमेरिका देशयोः अमेरिका देशः भारतात् dash दूर. This is comparison between two. So दूरतरः। उत्तमं दूरतरः। धन्यवादः भगिनी। धन्यवादः महोदय। कस्य प्रश्नाः सन्ति? अस्ति हाँ। अमेरिका देशः पुल्लिङ्गमेव। ओके ओके। नपुंसकलिङ्ग अपि भवितुं शक्नोति न महोदय? देशं द्वयोः। देशं तु नास्ति देशः एव मया श्रूयते। भारतं वयम् उक्तः। न भारतम् इट्स् अ नेम् ऑफ अ कंट्री बट देश इति शब्द। बट वी कॉल मदरलैंड। भारतः भारतं द्वयोः द्वितीया विभक्ति। द देशं मम देशं। देश इज अ पुल्लिंग शब्द always. We have to find the not what it refers to but the shabda itself. Okay. For example, you must have known that in the Strilinga Patni is known in 3 genders, right? Patni as in Strilinga, yeah, and Daraha it's in Pullinga Shabda, always Bahuvachane, Daraha, and Kalatram, Kalatram. All 3 links are denotes the same thing, wife, but all Shabdas are in different genders. So Shabda matter. Shabdas, we belong everywhere. The link. महोदय दारा अस्ति तो दारा तो आकार अस्ति, आकार तो स्त्रीलिंग। दाराः, see दाराः is सर्वदा बहुवचने एव अस्य प्रयोगः भवति। सर्वदा बहुवचन शब्दः परन्तु अकारान्त शब्दः पुल्लिंग शब्दः परन्तु दाराः इति
बहुवचने एव अस्य प्रयोगः। अस्तु अस्तु अस्तु। तो तत् अकारान्ते अस्ति ते दारः दारौ दारः दार एवं हाँ दारः दारौ दाराः, परन्तु अस्तु। तत्र दारः एव प्रयुज्यते। बहुवचन। अस्तु महोदय, धन्यवादः। Now I think I understand, Mahodaya. Avagatam इदानीं बहुवचन क्यों होता है दारा का? दारः पहले ऐसे शब्द है दा- जो हमेशा बहुवचन में यूज होता है। अच्छा, क्योंकि अच्छा मतलब हम लोग आउट ऑफ द रिलेशन, बट यदि कोई मांगता है तो बहुत सारी पत्नियां मांगता है ना, एक पत्नी से वही। संतोष नहीं होता। अस्तु तर्हि एतावत् पर्यन्तं यत् अधीतं तेषु कापि सन्देहः अस्ति वा? न महोदय। श्योर? आम्। at least 70 to 80% avagatam, Mahodaya. तर्हि अद्य वयं तद्धितान्त अव्ययानि आरम्भं कुर्मः। एतत् अस्माभिः अधीतम्, अस्माकं सम्भाषणवर्गे अस्माभिः अधीतं, परन्तु ते शब्दाः तद्धितान्तशब्दाः इति न ज्ञातम्। यदा तसिल् प्रत्ययः अस्ति। Okay, if you want to go, anyone wants to leave, you can. You don't have to ask my permission. पंचमे अर्थे प्रत्ययः तसिल् प्रत्ययः। तः तः इति श्रूयते, ग्रामतः नगरतः। यदा अस्माकं सम्भाषणकक्षाः अभवत् तस्मिन् समये प्रथम एव तः तः इति श्रूयते। पंचमा विभक्त्यस्य पर्याय एतस्य प्रयोगः भवति। गृहतः इत्युक्ते गृहात्, नगरतः इत्युक्ते नगरात्, ग्रामतः इत्युक्ते ग्रामात्। ग्रामात् आगच्छति, नगरात् आगच्छति, गृहात् आगच्छति इति। तस्मिन् वयम् उपपदः पञ्चम्याः स्थाने उपयुज्य महता। हाँ, पंचमे अर्थे इति तसिल् प्रत्ययस्य प्रयोगः भवति, पंचमी विभक्त्यर्थे। अस्तु महोदय, धन्यवादः। पुनः ततः, इतः, कुतः, यतः एतदपि अव्ययानि सन्ति। सर्वतः, पुनः त्वतः इत्युक्ते त्वतः मतः। हाँ, त्वतः, त्वत्तः, इट्स् नॉट त्वतः, त्वत्तः फ्रॉम यू, त्वत्तः, मत्तः फ्रॉम मी, भवत्तः फ्रॉम भवान्, सर्वतः फ्रॉम एवरीवेयर। ओके महोदय। तो सर्वेभ्यः प्रायः सर्वेभ्यः नामपदेभ्यः एतस्य प्रयोगः भवति। महोदय, भवान् कथं भवतु? भवतः अस्ति भाव ततः संयुक्त अस्ति तो। हाँ, भवत् एंड तः, भवत् एंड तः, भवत्तः, भवत् इति प्रातिपदिकं प्लस तः, प्रकारद्वयं। द्विवारम् अस्ति तः। आम्, द्विवारम्। इत्युक्ते भवत् सकारान्ते सः इति प्रत्ययः। सर्वेभ्यः नामपदेभ्यः भवति। So it can be applied to all नामपदं सुबन्तं। रामतः अपि भवितुम् अर्हति, सीतातः अपि भवति, फलतः अपि भवति, मित्रतः अपि भवति। अहम् एकं वाक्यं वदामि किम्? तसिल् प्रत्ययः योजयित्वा एकं वाक्यं वदामि किम्? हाँ, वदतु। अहं बेङ्गलूरुतः अयोध्यां गच्छामि। अयोध्यातः वाराणसीं गच्छामि। वाराणसीतः अहं पाण्डिचेरी नगरम् आगमिष्यामि। अत्रतः अहं मुम्बै नगरं गच्छामि। उत्तमं भगिनि, उत्तमं मातः। ग्रामतः इत्युक्ते ग्रामात्, इत्युक्ते मकार इति श्रूयते। ग्रामात् इत्युक्ते ग्रामतः। कस्मात् इत्युक्ते कुतः, तस्मात् इत्युक्ते ततः, सर्वस्मात् सर्वतः, यस्मात् यतः। These are all yasmat we use for denoting reason also. Anena,
येन कारणेन यतः ततः अस्माभिः पूर्वमपि प्रयुक्तम् अत्र ततः कृते अत्र कृते किं योजयामः? अतः एव अत्र इस् त्रल् प्रत्यय विल कम दिस इज पंचमी तसिल प्रत्यय अस्तु ततः इज फ्रॉम देयर इतः फ्रॉम हियर इतः तत्र गच्छामि ततः अत्र आगमिष्यामि इट्स लाइक दैट इतः फ्रॉम देयर कुतः फ्रॉम वेयर सर्वतः फ्रॉम एवरीवेयर त्वत्तः भवत्तः फ्रॉम यू मत्तः फ्रॉम मी अवगन्तुं शक्नुवन्ति वा? सो नाउ मेक वन सेंटेंसेस ईच ततः मैथिली भगिनी ततः श्रीधरः for I can say नगरस्य नाम अपि वक्तुं शक्नोमि कल्कत्तातः बङ्गलूर आगच्छति इदानीं ततः इति प्रयोगं करोतु so ततः it's replacement is सर्वनाम शब्द so you cannot use directly so first you say Bangalore नगरतः अथवा मुंबईतः कलकत्ता नगरम अथवा बेंगलुरु नगरम आगच्छति तथा ततः कुत्र गच्छति ततः बम्बई गमिष्यति मुंबई नगरम गमिष्यति बम्बई नगरम गमिष्यति इतः अस्तु शर्मिला जी इतः फ्रॉम हियर कुतः अहं कुतः गमिष्यामि बेंगलूरुतः कुतः गमिष्यामि इतः इतः वेरी इतः you came from somewhere you came to Bombay from somewhere itah kutra gacchami इतः अयोध्या नगरं गमिष्यामि itah अहम् उपयुज्यामः महोदय इतः वदतु अहं जामनगरे अस्मि इतः अहं द्वारकापुरीं गच्छामि उत्तमम् कुतः आगच्छति भगिनी अहं मुम्बईतः आगच्छामि तो कुतः आगच्छति फ्रॉम वेयर डिड यू कम सर्वतः फ्रॉम एवरीवेयर पद्मावती भगिनी सर्वतः good things let it come to us from everywhere we learned sir सर्वतः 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 आशीर्वादं मम आगच्छामि आगच्छन्तु आशिषः आगच्छन्तु माम वा मम मां भवितुं शक्नोति क्या पूछना चाहती है भारती जी द्वितीय विभक्ति लगेगा ना मुझे सब जगह से क्या मां सर्वतः आशीर्वादं प्राप्नोमि प्राप्नोमि नहीं आगच्छन्तु इसने उन्होंने बोला आगच्छन्तु आगच्छन्तु let it come महोदय is this can this be used सर्वतः वायु वाति इदानीं सर्वतः उष्णम् अस्ति can we say is it वाति when you are using a vayu it should be vati वाति सर्वतः वाति अस्ति also you can say vati is itself a kriya pada so it blows oh सर्वतः वाति vayu vati is vatu only और इदानीं सर इदानीं सर्वतः उष्णं भविष्यति इदानीं भविष्यति न भवति अस्ति अस्ति
अस्ति अथवा भवति। त्वत्तः भवत्तः त्वत्तः पानीम् इच्छामि। उत्तमम्। त्वत्तः अहं संस्कृतं पठामि। उत्तमम्। त्वत्तः मत्तः तव किम् इच्छति? साहाय्यम् इच्छामि। मत्तः किम् इच्छति? संस्कृतज्ञानम् मत्तः इच्छामि। ज्ञानम् इच्छामि। संस्कृतज्ञानम् इच्छामि। धन्यवादः। यथाशक्ति अहं दातुं प्रयत्नं करोमि। अहं भवतः बहूनि ज्ञानं प्राप्नोमि। बहूनि न स्यात्, बहु ज्ञानं। ज्ञानम् इति नपुंसकलिङ्गशब्दः। प्राप्नोमि। अस्तु। भवन्तः अहं व्याकरण ज्ञानं भवान् नास्ति अत्र, भवत्तः। भवन्तः अहं व्याकरण ज्ञानं प्राप्नोमि। उत्तमम्। ईश्वरस्य कृपा वयं सर्वतः प्राप्नुमः। ईश्वरस्य कृपा सर्वतः भवति वा ईश्वरतः एव भवति? ईश्वर सर्वत्र एव अस्ति। न, ईश्वर सर्वत्र भवेत्, परन्तु ईश्वरस्य कृपा ईश्वरतः एव आगच्छति। अहं मम कृपा न भवति तत्र। ईश्वरस्य कृपा वयं सर्वतः प्राप्नुमः सम्यक् नास्ति महोदय। किं वदति भगिनी माता? ईश्वरस्य कृपा वयं सर्वतः प्राप्नुमः। सभी तरह से, सभी ओर से, सभी जगह से हम ईश्वर की कृपा प्राप्त करते हैं। वो सर्वत्र महोदय कृपया महोदय वदति। तिष्ठतु एकं पदम्। महोदय मत्तः। क्या चीज? मत्तः बाकी है। मत्तः भवन्तः किम् इच्छन्ति? ज्ञानम् इच्छामि। हाँ, बस। त्वत्तः अहं ज्ञानम् इच्छामि। हाँ, उत्तमम्। इदानीं सप्तम्यार्थे त्रल् प्रत्ययः। सप्तम्यार्थे, सप्तमी अर्थे तल् प्रत्यय। सप्तमी कुत्र प्रयुज्यते? अधिकार अधिकरणं किञ्चित् स्थानं प्रदर्शयति खलु। तर्हि तत्र, अत्र, सर्वत्र, एवम् एते शब्दाः अस्माकं यदा सम्भाषण कक्षा अस्माभिः स्वीकृता तस्मिन् समये एव अत्र तत्र सर्वत्र एव तस्य प्रयोगः अस्माभिः दृष्टः खलु। तत्र, अत्र, यत्र, कुत्र गच्छति, यत्र गच्छति तत्र आगच्छति, एवमेव सर्वत्र, इतरत्र, इतरत्र इत्युक्ते एल्सवेयर, अन्यत्र, उभयत्र, एकत्र, बहुत्र, दिस आर ऑल अव्यय पदानि, but these are all तद्धितान्त शब्दा using tral pratyaya. Tral is a तद्धित pratyaya. It denotes seventh vibhakti, saptami vibhakti, a sthan. So kutah agacchati, अतः कुत्र अस्ति, who is a form of kim. Kim, it has an adesha of who and then added with a tral or tah pratyaya. In the Panchami also we have learned kutah agacchati. It's not kim tah, but kutah agacchati. Similarly, in the Saptami also it will be kutra, kutra gacchati, in that sense. तो कु उसका प्रातिपदिकम होगा महोदय? किम का प्रातिपदिकम? किम शब्द को चेंज, कम को कु आदेश होता है, किम को कु आदेश होता है, तो कुत्र ये प्रातिपदिक नहीं है, ये अव्यय पदम है, इसको और कुछ चेंज नहीं कर सकते हैं। कुत्रम कुत्रे कुत्राणि नहीं होगा इसका। ओके। कुत्र गच्छति एव भवति। और इसका जो प्रयोग होता है इट्स वेरी लिमिटेड। सो किम शब्द पे किम शब्दाय भवति। अच्छा, उसको आदेश कु का है। हाँ, तो कु शब्द में सर्वनाम शब्द होता है और बहु, ये तीन शब्द जो होते हैं उसी में उसका प्रयोग होता है। एते शब्देभ्यः एव भवति, सामान्य शब्देभ्यः न भवति। वी कैनॉट से रामत्र, रामे अस्ति परन्तु रामत्र अस्ति इति वयं वक्तुं न शक्नुमः। रामात् इक्वल टू रामतः, परंतु रामे इज नॉट इक्वल टू रामत्र। सत्यम।
So it will be used only for some specific words. First is a ku shabda, which is basically a kim shabda, sarvanam shabda, and all these other sarvanam shabda like idam, atra, tatra, what idam and yat, tat, ete shabdaha, and bahu shabdaha. Bahu plus tra, bahutra. Bahu, ubhaya, itara, tatara, itra, tatra, ete shabdaha santi. So tatra is tad and tral. It's called tatra. Tada iti pratipadikam and tral pratyaya is called tatra. Atra is idam plus tral. Atra. Yatra is yad plus tral. Kutra is kim or ku plus tral. Sarvatra is sarvasmin, is the same thing. Sarvatra or sarvasmin, because it is a seventh vibhakti, it have the same meaning of saptami vibhakti. Sarvatra bhavati, sarvasmin bhavati. इथे सर्व नामानी संति ना महोदय, यद, किम, इदम। इसमें क्या है देखिए, मैंने अभी क्या बोला है, ये सबसे पहले जो है किम शब्द जो कु इसका आदेश होता है उसके साथ होता है, और सर्वनाम शब्द जितने होते हैं उसके साथ होता है, और केवल बहु शब्द जो है उसके साथ होता है, और इसके छोड़ करके किसी के साथ नहीं होता। तो हम सामान्य नाम पद में हम लोग इसका उपयोग नहीं कर सकते, जैसे रामत्र नहीं हो सकता इसमें। Mahodaya, if I may say, in the Parichaya, I think we have a lesson where Dilipas Kutaha Mama Putraha Nasti. It is a special upyoga, kutaha in the why, in sense of why. It is not kutaha, it's not from where. Kutaha panchami arthasya prayoga nasti, parantu why ityasya arthe prayoga asti. It does not mean from where I don't have the sun, but why I don't have the sun. Reason. So sarvatra means sarvasmin, bahutra means bahushu, sarvatra bhavati, bahushu sthaneshu bhavati. Ityartha. Asmin pradeshe atra. You will have the meaning when you are giving the exam. You will have the meaning that defined. Do the vigraha vakyam of atra. So atra is yat. Asmin pradeshe is atra. Tasmin pradeshe is tatra, or they will just give the vigraha vakyam asmin pradeshe equal to what? So you have to give atra. Tasmin pradeshe tatra. Anyasmin pradeshe elsewhere anyatra. Pradeshe ityukte sthane. Sthane. Pradeshe here is sthane. तो लेखितव्यम आवश्यकं नास्ति, तत् स्थाने एवं अस्मिन् स्थाने वक्तुं शक्नोति, परंतु in here when we are doing a grammatical, in grammar में क्या कहा है, तो प्रदेश के हिसाब से इसका अर्थ होता है स्थान में है, वही। तो ये स्थान लिखना जरूरी नहीं है। हाँ, स्थान लिखना जरूरी है क्योंकि हम लोग सप्तमी का प्रयोग करते हैं ना। हाँ। सप्तमी क्या दिखाता है कि ये यहाँ पर है। उदाहरण बहुत्र स्थाने। हाँ, तो क्या बहुत्र स्थानेषु एवं लेखितुं शक्नुमः। हाँ, बहुत्र मीन्स बहुषु स्थानेषु। बहुत्र मीन्स बहुषु स्थानेषु। एवं तदर्थः। हाँ महोदय, किम को कथम अभवत्? किम को कु आदेश होता है और कुत्र भव होता है। अस्तु। कस्मिन् प्रदेशे कुत्र, एकस्मिन् प्रदेशे, एकस्मिन्, टुगेदर, ऑल इन वन प्लेस, सर्वे एकत्र भवति, एकस्मिन् स्थाने एव समागताः, इन दैट सेंस। यस्मिन् प्रदेशे यत्र। तो एतावत् पर्यन्तम् अवगम्यते वा? आम् महोदय। महोदय।
Then we have some more avyayas having da or danim pratyaya. Saptamyarthe kalvachak shabdah kalam pradarshayati yada tada kada sarvada anyada. This dach pratyaya. So after the it sangya only da will remain. Yada tada kada sarvada anyada. And danim pratyaya is used only for these two, idanim and tadanim. Out of that, there is no other shabdas. Only idanim and tadanim. Now and then. Asmin kale idanim, now. Tasmin kale tadanim, that time. So we have to just learn the meaning of it. Or if they ask tasmin kale, to have to use appropriate tadhitanta padam. Asmin kale means idanim. They will give you asmin kale, to have to choose idanim. Tasmin kale tadanim. Anyasmin kale anyada, another time. Sarveshu kaleshu sarvada. I think sarvada we use it generally while talking also. Yeah, sir, atra tadanim tada api vatum shaknoti. Yeah, tadanim tada same time, at that time only. We have two pratyayas, two different pratyayas. Here dach pratyaya and is a danim pratyaya. Danim can be used only with in two meanings, idanim and tadanim. There is no other word, only two words. Okay. Da is used everywhere. Everywhere. Mahoday, da और दाच प्रत्यय सदृशम से सेम भवति. दाच में से चकार का लोप होता है, इस संज्ञा से केवल दा रहता है. अंतिम रूप आपको दा ही दिखेगा, लेकिन प्रत्यय दाच है. तस्मिन काले कदा, when. Yasmin kale yada, when or at what time. So they will give you the. सर दा और दानिम दोनों का मतलब तो एक ही होता है ना. हाँ, एक ही होता है, प्रत्यय दो है, लेकिन दानिम प्रत्यय जो है सिर्फ दो जगह यूज होता है, तदानिम और इदानिम, और कोई नहीं है. मीनिंग तो सेम ही है. अस्तु. केवलं पठनाय एव अस्य अर्थः भवन्तः सर्वे अर्थः जानन्ति इति मन्ये. So we are just taking it in a faster. संदेहः अस्ति चेत् पृच्छन्तु कृपया. Now तद्धित अव्यय पदानि having a tha or tham pratyaya. Yatha, tatha, sarvatha, ubhayatha, anyatha. So these are all shabdas we use on a daily basis, but we now understand that these are all tadhitanta shabda. That is all we want to say. Which pratyaya is also not important. Ha or tham pratyaya. So katham is meant by kim plus tham pratyaya. Kim rupam plus tham. How? Itham is idam plus tham. Thus. Yena prakarena. So they will give you an example of in the exam. Yena prakarena. So you have to give the reply as yatha. According to. Tena prakarena tatha. तो थम प्रत्यय के लिए कथम और इथम ये दो ही है. हाँ. तो सर्व प्रकारेण सर्वथा. येन प्रकारेण कथम. इदम मतलब येन प्रकारेण इत्थम. उभय प्रकारेण उभयथा. अन्य प्रकारेण अन्यथा. So these are the shabdas you have to just remember. Nothing to explain here. So if they give the vigraha vakyam in the exam as tena prakarena, you have to write tatha. Sarva prakarena sarvatha. Ubhaya prakarena, then ubhayatha. Accordingly, you have to write. Tam and tham. Ham and tham pratyaya. Ha and tham. Astu. Shanka nasti khalu iti manye? No. You have to just remember this name. We have time. So Visishta Tadvitantaha Shabdaha
we'll just go through it. We have started with Vaiyakaranaha. Vyakaranam adhite vetti va. The one who studies or knows Vyakaranam. So there are very few people who can say that they know Vyakaranam, but we are all in the process of study the Vyakaranam. So we are all future Vaiyakaranaha. Vyakaranam adhite vetti va. Vyakaranam janati athva adhite. Viti. Nayyayikaha. Nyayam adhite vetti va. Vetti means to know. And adhite to do the adhyanam. Nyayam janati iti. Mimamsakaha. Mimamsam adhite vetti va. अथवा मीमांसाम जानति इति. अधीते और व्यक्ति दोनों शब्द का उपयोग करना है महोदय. अतः हाँ, एक जो है वो अध्ययन करता है उसको भी वैयाकरण बोलते हैं, और जो जानता है उसको भी वैयाकरण बोलते हैं. अस्तु महोदय, धन्यवाद. वैदिकः वेदम अधीते वेत्ति वा. अधीते वा वेत्ति, जैसे वेत्ति वा हम लोग ऐसे लिखते हैं, लेकिन अधीते वा वेत्ति दोनों में से कोई भी. वेदम जानाति इति. So no one can tell from either or. So व्याकरणम अधीते सापि वैयाकरणः, व्याकरणम वेत्ति सापि वैयाकरणः. Va is or, the one who knows or who studies व्याकरण. In that sense. क्या हुआ? क्या चीज, एक बार फिर से बोलिए. वेत्ति. वेत्ति वेत्ति का मतलब जो चीज जानता है, जो इसमें पारंगत है, वो जो पंडित है वो. तो हम लोग बोल नहीं सकते कि हम लोग व्याकरण जानते हैं. हम लोग क्या करते हैं, हम लोग पढ़ रहे हैं, तो हम लोग वैयाकरण है. तो हम लोग पढ़ने के सेंस में वैयाकरण बोलते हैं. और जो बहु महापंडित होते हैं, जैसे पुष्पा दीक्षित है या हमारी सौम्या कृष्णपुर है, वैसे वो लोग बोल सकते हैं कि वेत्ति वा, जानाति वा. हम लोग बोल नहीं सकते कि हम लोग सब जानते हैं, हम लोग पढ़ रहे हैं. पाणिनि महोदय अस्ति. हाँ, पाणिनि महोदय स्वयं एव व्याकरणस्य रचिता. तो वेदम जानाति अथवा वेत्ति, अधीते वेत्ति वा इत्युक्ते वैदिकः. तो विद धातु का व्यक्ति होगा ना. हाँ, विद धातु. विद धातु. समझ में आ रहा है सबको अभी तक? सो महोदय विशिष्ट तद्धित किम अस्ति? कोई विशिष्ट शब्द है हम लोग प्रयोग में आता है, और जो तद्धित शब्द है, तद्धितांत शब्द है, और उसमें और कुछ नहीं है उसमें डिफरेंस. खाली हम लोग को नाम, इसका मतलब क्या है वही जानना है बस. अस्तु. वैदिक और वैद्य में क्या फर्क रहता है? एक वैद्य जानता है और वैद्य है वो औषध जानता है. अच्छा. भवः भवा भवम बिलोंगिंग टू, उसमें घ अथवा त्यक प्रत्यय होता है. महोदय एक निमिषम. वेदम अधीते, who studies the Ved. वेति, who knows the Ved. वेद जानाति. वेति जानाति तो एक ही हुआ, इसीलिए तो मैंने क्रॉस साइड में उसको ऑप्शनल दिया हुआ. अस्तु. भवः भवा भवम, इनमें घ प्रत्यय होता है और त्यक प्रत्यय होता है. जिसमें त्य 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 दिखाई दे रहा है वो त्यक प्रत्यय है, और य लास्ट में दिखाई दे रहा है वो घ प्रत्यय है. राष्ट्रीयः, राष्ट्रे भव बिलोंग्स टू अ नेशन, और नेशनल जिसको हम लोग बोलते हैं इंग्लिश में. ग्रामीणः, ग्रामे भव बिलोंग्स टू विलेज, विलेजर एज वी से. दाक्षिणात्यः, here अत्यक प्रत्यय. दक्षिणास्याम दिशि भव, one who belongs to the south, southerns. दक्षिणे भव. सर यहाँ कैसे पता चलेगा कि घ प्रत्यय है कि त्यक है? वही तो मैं बोला ना, ये आपको ये स्तर में आपको प्रत्यय जानने की जरूरत नहीं है. ये खाली आप राष्ट्रीय है तो राष्ट्रीय शब्द का अर्थ क्या होता है वही आपको लिखना है. जैसे राष्ट्रीय भव, बस ये तो मैंने लिखा कि इसमें घ और त्यक प्रत्यय होता है. इट इज कमिंग देयर नॉट त्या त्या. त्य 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 जिसमें दिखता है वो त्यक प्रत्यय है,
और जिसमें य दिखाई देता है वो घ प्रत्यय है। हम लोग आगे 6 प्रत्यय पढ़े थे जिसमें ईय आदेश होता था, ईय, और इसमें होता है य। थोड़ा का डिफरेंस है। राष्ट्रीय, राष्ट्रे भव बिलोंग्स टू नेशन, नेशनल। ग्रामीण, ग्रामे भव बिलोंग्स टू विलेज, वही पढ़ा बड़ा है उसको विलेजर बोलते हैं। अब दाक्षिणात्य, द वन हु रिसाइड और स्टेज और बिलोंग्स टू साउथ और इन द सदर्न डायरेक्शन, दक्षिणे भव। पौर्वात्य, पूर्वस्याम दिशि भवः, पूर्वे भवः। पुत्रत्यः, पुत्र भवः बिलोंग्स टू विच प्लेस, तत्रत्यः, तत्र भवः बिलोंग टू दैट प्लेस। तो इसमें हम लोग पहले जैसे हम लोग दंत्या बोलते हैं, ओष्ठ्य बोलते हैं, मूर्धन्य बोलते हैं, मूर्धन्य शकार, दंत्य शकार जिसको बोलते हैं ना, तो दंत्य वो प्रत्यय होता है, वो तद्धित शब्द है, तद्धितांश शब्द है। दंत्य, मूर्धनी वहां से उच्चारित होते हैं, तो वो शब्द है या वो वर्ण है, वो दंत्य वर्ण है या मूर्धन्य वर्ण है, इसको हम लोग बोलते हैं। समझ में आ रहा है आपको? यस तनः ह्य भवः, ये तन प्रत्यय है। ह्य भवः हैपेंड यस्टरडे, श्वस्तनः विल हैपन टुमारो, अद्यतनः हैपनिंग टुडे। Adyatanah we have heard it often. हाँ, ह्यस्तनः, ह्य भवः already happened yesterday, श्वस्तनः will happen tomorrow, Sir, अद्यतनः happen today. sir, one small doubt, sir. Sorry to interrupt. No, it's okay, perfect. Sir, in the previous slide, when we were writing the Vigraha Vakya for Grami Bhavaha, is that a notation or I mean like I thought it must be Gramasya Bhavaha because belongs to village. नहीं, सप्तमी अर्थे ग्रामे भव, Grame bhava. रामस्य सप्तमी विभक्ति रामे इति, राम शब्दस्य रामे, ग्राम शब्दस्य ग्रामे। Okay. Fine, sir. Belongs to. Yeah, because I thought belongs to, I translated it directly to Sanskritam, it becomes Gramasya, I thought. See, gramasya itself is a shashti vibhakti. Yeah, that is what I thought, because तो belongs to village. हम जैसे हम बोलते हैं कि गांव का है, Yeah, right. गांव का है गांव तो में षष्ठी है, हो जाएगी। यहाँ गांव में है, Yeah, गांव में गांव यहाँ में yeah, रहते हैं। that's right. Thank you. अद्यतनः, अद्य भवः happens today. सनातनः, सना भवः, so अस्माकं हिंदू धर्म सनातनः धर्मः. It is happening all the time. We don't know since when it has started. It is अनादिकाल. सर यहाँ सन होना चाहिए कि सना होना, सना कैसे हो गया? सनातनः, सना is a नित्यम, सना शब्द सना प्लस तनः, सनातनः. Okay. Sir, पुरातनः, belonging something happened in the past or something belongs in the past. Pura bhavah happened in the past. Sometimes we come to know that we read somewhere Pura kale ekah raja asit. So we know Pura happened in the past. So here Dantyah, Dante bhavaha. This will come in the exam. So if you are those who are preparing for the exam, please note it down. Dante bhavaha. They will just say either Dantyah, you have to write the Vigraha Vakyam, or they give you Dante bhavaha, so you have to give Dantyah. Sir, then Kantyah. in practice we should be using Dantyah, Puratanaha, Kantyah. Okay. अत्र संयुक्ताक्षर अस्ति, तत्र भिन्नम् अस्ति। किञ्चित् अद्यतनः, सनातनः, तत्र पूर्ण अक्षरम् अस्ति। अत्र तो कंठ्य दन्त्यः,
There is a Shabda change. So we are Sulin. not going into, so this is already confused by using the pratyaya. So we are not Ah, getting any Mahoday. pratyaya inside. Agree. So just see the belonging to. The meaning is belonging to. We also say adyatana kale, isn't it? Adyatan kale. This is a difference. Whatever happens today or nowadays, you can say adyatana kale. Kanthya is kanthe bhava, gutturals. Talavya, taluni bhava, talu. Which Like we say originates from talavya talu. shakara, murdanya shakara. Exactly. So tale bhava, from originating from that place. तो तालु नी Oshtya. होगा, नी कैसे आया? तालु शब्द, ये तालु शब्द का जो सप्तमी होता है वो तालु नहीं होता है. हम एक बार चेक कर लेते हैं. उकारः आत्मन शब्दवत् महोदय. आत्मनि only there. तालु स्त्रीलिंग अस्ति वा? नहीं. तालु तालव्यः नास्ति, तालव्यः अस्ति. Talavya means belongs to palatal. Can be said, Mahoday? Yes. Talavya means belongs. Talu is a ukaranta napunsaklinga shabda. Taluni. It is talu, taluni, taluni is a prathama vibhakta. Like madhu. Madhu, shabda. madhuni. Madhu, madhuni, madhuni. Similarly, taluni. Oshtya, oshthe bhavaha. Now there are some specific words like samajam rakshati iti samajikaha. Samajam rakshati. Who protects the society. Samajikaha. Sabhayam sadhu sabhyaha. So generally we say the one who behaves properly, it is called sabhyaha, or a member is also called sabhyaha. But here the original meaning is sabhayam sadhu, one who behaves properly in the meeting or gathering. Mukham iva, mukhyaha, one who is like the face, the front person. The face or very important person is called mukhyaha. From this only this mukhya came, is it, Mahodaya? But because it represent the mukham. So for the entire body, mukham is the main thing. The person looks first at the mukham. So it's like the, what do you say, the Pradhanam. Representative of us. Mukhyaha. Pramukhaha. Pramukhaha, whatever. Samajam rakshati, samajikaha, nava tarati, navikaha. So we have done that. Now plus tan pratyaya. So here tan pratyanta striling shabdaha prayasha ikarantaha bhavanti. Adyatani kakshya. Shwastani kakshya. So is tana, it's not happening. Adyatana kakshya na bhavati. Adyatani kakshya. तो यहाँ लिंग लग सकता है, अद्यतनी हमने बोला. अद्यतन में अद्यतन में लिंग होगा, लेकिन बाकी सब में नहीं. अस्तु तर्हि अद्य वयं स्थगयामः. अग्रिमे I want to take a class on 1st of May. Are you all free? 1st of May. We'll have a little bit. What day, Mahodaya? Thursday. Monday. Thursday. 1st of May is Thursday. Astu Mahodaya. So we'll take a class at around, say, between 9:30 to 10. सम्यक् अस्ति. किं कारणेन महोदय मध्ये स्थापयामः? वयं किञ्चित् अग्रे गन्तुम् इच्छामः खलु. बहवः वर्गाः अभवन् खलु.